ओम मूर्धनं दिवारतं पृथ्वीजापेश्वाननमृताय जातमग्नो कविगो सम्राजमति सिञ्जनानामासन्नापात्रो जनयन्तु देवाः धूपमाघ्रापयामि प्रत्यक्षदीपं दर्शयामि धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि यथा भागदा इदं फलं निवेदयामि ओं देवस्य पादपृथवे अश्विनोर्बाहुभ्यां पूष्णहस्ताभ्यामादते मध्ये मध्ये पानीयं समर्पयामि उत्तरापोषणं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि ताम्बूलं समर्पयामि अधा अस्य श्री स्वामिनः सहस्रदीपालंकरण सेवा महोत्सवे वेदेतिहास पुराण स्तोत्र दिव्य प्रबंधादीनवधारय तेषु प्रथमतः ऋग्वेदमवधारय अरुणप्पाड् ऋग्वेदम् ओम अग्निमीले पुरोहितं यज्ञस्य देवमृत्विजं होतारं रत्नधातामं हरिः ओम स्वस्ति ततः यजुर्वेदप्रिया यजुर्वेदमवधारय यजुर्वेदम् ओम इषेत्वोर्जे वायवस्थोपायवस्थदेवो वस्सविता प्रार्पयत् श्रेष्ठतमाय कर्मण आप्यायद्भवग्न्या देव भागमूर्जस्वती पयस्वतीः प्रजापतिरणमीवा यक्ष्मामावस्तेन ईशदा माघजगुंसो रुद्रस्य हेतिः परिववृणत् ध्रुवा अस्मिन् गोपदौ स्यात् बह्वीर्यजमानस्य पशून् पाहि ओम स्वस्ति सामवेद प्रिया सामवेदमवधारय अरुणप्पाड् सामवेद अद्याया हि वेतने गृणानो हव्यदादने निहोता सत्स्य बर्हिषि ओम स्वस्ति अथर्ववेद प्रिया अथर्ववेदमवधारय अरुणप्पाड् अथर्ववेद ओम शन्नो देवीर्भिष्टाढापो भवन्तु वेदने संयोरभिस्रावन्वनः ओम स्वस्ति क्षेत्रमाहात्म्यमवधारय वेंकटाद्रिसमस्तानं ब्रह्मांडे नास्ति किंचन वेंकटेश समो देवो न भूतो न भविष्यसि ओम स्वस्ति ओम स्वस्ति अधा रामायणमवधारय मानुषाद प्रतिष्ठात्मकमः शाश्वती समाः यत्क्रौञ्चमिथुनादेकमवधेः काममोहितो मानुषाद प्रतिष्ठात्मकमः शाश्वती समाः यत्क्रौञ्चमिथुनादेकमवधेः काममोहितो ओम स्वस्ति श्री विष्णुपुराणमवधारय अरुणप्पाड् श्री विष्णुपुराणम् अंशे षट्भिस्समाकीर्णमङ्गैर्वेदमिवापरम् पुराणम् वैष्णवम् चक्रे ज्येष्ठम् वन्दे पराशरम् पराशरम् मुनिवरम् कृतपूर्वाह्निकक्रियम् मैत्रेयः परिवप्रच्छ प्रणिपद्याभिवाद्य च ओम स्वस्ति श्रीमत्सुदर्शनशतकमवधारय सुदर्शनशतकम् रंगेश विज्ञप्ति करामयस्य जकार चक्रेश निधुन्निवर्तये समाश्रयेऽहं वरपूरणीयः तं घोरनारायण नामकं मुनिं सौदर्शन्युज्जिहाना दिशि विदिशि तिरस्कृत्य सावित्रमर्चिः बाह्यावाह्यान्धकारक्षकदगदगदङ्कार भूम्ना स्वधाम्ना दोः कर्जो दूरगर्जद्विबुधरिपुवधो कण्ठवैकल्यकल्या ज्वालाजाज्वल्यमाना वितरतु भवतां ईप्सया ओम स्वस्ति श्रीमद्भगवद्गीतामवधारय श्रीमद्भगवद्गीता नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति
शयति मारुतः। ओम स्वस्ति श्री विष्णुसहस्रनामस्तोत्रमवधारय। सहस्रनामस्तोत्रम् शङ्खवृन्नन्दके चक्रे सारङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः। शङ्खवृन्नन्दके चक्रे सारङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः। ओम स्वस्ति तिरुनाम संकीर्तनमवधारय। तिरुनाम संकीर्तनम् नादनीराजनमवधारय। हरळप्पा नादनीराजनम्। స్వస్తి. అందరూ లేచి నిలబడండి అమ్మా. నమస్కారం చేసుకోండి గట్టిగా. గోవింద ప్రియాకాండాడ కళ్యాణ ధనేర్ధనేర్ధన దేవేంద్ర నివాసాయ శ్రీనివాసాయ మంగళం. స్వర్ణ నివాస గోవింద. యాదాద్రి తిరుమలేశ గోవింద.